भारतवर्ष पर्वाणाम देशः अस्ति। संपूर्ण पर्वेषु सभी पर्वों में होलिका का है ना, या होलिकोत्सव का विशेष स्थानम अस्ति। विशेष स्थानम अस्ति। होलिकोत्सव भारतस्य एकः महत्वपूर्णः पर्व अस्ति। भारतस्य जनाः, भारत के लोग है ना, भारतस्य जनाः आनंदेन होलिकोत्सव आयोज्यन्ते या आयोजन्ति। जनाः होली अवसरे स्नेह प्रेम प्रकटयन्ति। धार्मिक ग्रंथे कथ्यते, कहा जाता है कि हिरण्यकश्यपस्य भगिनी पति है होलिका प्रहलादम अंके गोद में, अंगे उपविश्य गोद में बैठाकर, है ना, अग्नौ प्रविशति। अस्मिन् अग्निकुंडे होलिका भस्मीभूता माने जल गई। प्रहलाद न अजलयत असत्य सत्यम विजयम अभवत माने असत्य पर सत्य से विजयम
अभवत्। तब तदा जनाः होलिकायाः होलिकोत्सव पर्व आयोज्यामास। संपूर्ण जनाः आपसे रंगः अबीरः खेलित्वा प्रसन्नः भवन्ति, है ना। तस्मिन् अवसरे विभिन्नाः पक्वानाः जनाः खादन्ति। ठीक। संस्कृत भाषायाः महत्वम्। संस्कृत भाषा माने आकारांत कथी हुआ, भाषा का महत्व, है ना। अब देखिए, संस्कृत भाषा सर्वेषु भाषासु, चाहे सर्वेषु भाषासु महत्वपूर्ण भाषा अस्ति। महत्वपूर्ण, ध्यान दो, भाषा अस्ति। संस्कृतम, संस्कृत को देव भाषा अपि कथ्यते, माने संस्कृत को देव भाषा भी कहा जाता है। विश्वे 2792, माने सब 10 शतानी 2 नवीसति, है ना। 2792 भाषा अस्ति। सर्वेषु संस्कृतस्य महत्वपूर्ण स्थानम अस्ति। महत्वपूर्ण स्थानम अस्ति। संस्कृत भाषा सरलः परिमार्जितः च मधुरम अस्ति। देवगणाः संस्कृत भाषा वदन्ति।
ठीक है ना। संस्कृत भाषया संस्कृत भाषया अनुशासनम आगच्छति। पंडित जनाः पूजा यज्ञ विवाह अवसरे संस्कृत भाषायां मंत्रोच्चारण कुर्वन्ति। संस्कृत भाषया है ना, संस्कृत भाषा से आचार शील च संस्कार आगच्छति। वाल्मीकि रामायणम संस्कृत भाषायाम और लिखत। परोपकार शब्दस्य उत्पत्ति, परोपकार शब्द की उत्पत्ति है ना, परोपकारस्य ना, परोपकार है का खाली, परोपकार शब्दस्य उत्पत्ति परह जोर उपकार शब्देन भवति। एकः जनः अपरस्य सहायतां कुर्वन्ति, सहायतां करोति इति उपकारः कथ्यते। अब यहाँ देख लो, एक लोग दूसरे की सहायता करते हैं, यही उपकार कहा जाता है। उपकार मानव जीवनस्य आधार स्तंभः अस्ति। उपकारं विना मानवस्य जीवनं सफलं न भवति। उपकारेण एव मनः प्रसन्नः भवति। विद्वान ऋषि मुनीनां
जीवनम उपकारे एव वितन्ति। उपकारस्य उपकारेण मानवस्य कल्याणं भवति। दरिद्र जनेषु धनिकः मुद्राया च भोजनेन उपकारः धनिका उपकारः कुर्वन्ति। उपकारस्य मूल स्तंभः जनानां कल्याणम् अस्ति। उपकारेण मनः पवित्रः भवति। ठीक, अनुशासनम विश्वस्य जनानां विकासाय महत्वपूर्ण अस्ति। अनुशासन देशस्य आधार स्तंभ अस्ति। अनुशासनम जीवनस्य विकासाय अनिवार्य साधनम अस्ति। छात्राणां जीवने अनुशासनस्य महत्वपूर्ण स्थानम अस्ति। अनुशासनम अभावे अनुशासनम बिना छात्राणां जीवनम सफलम न भवन्ति। देशस्य सर्वे जनाः ब्रैकेट में धनिकाः
दरिद्राः राग द्वेष त्यागत्वा प्रेम पूर्वक अनुशासने निवासं कुर्वन्ति। देशस्य जनानां देशस्य जनाः अनुशासनं गृहीत्वा जीवनस्य विकासं कुर्वन्ति। अनुशासनेन मनः खिन्नः न भूत्वा प्रसन्नो भवति। हो गया।